मूर्तये ओम विश्वं विष्णु वषट्कारो भूतभव्यभूत्प्रभुः भूतकृत् भूतभृद्भावो भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानां परमागतिः अव्ययः पुरुषः साक्षी क्षेत्रज्ञोऽक्षर एव च योगो योगविदां नेता प्रधानपुरुषेश्वरः नारसिंहवपुः श्रीमान् केशवः पुरुषोत्तमः सर्वः सर्वशिवस्थाणुर्भूतादिर्निधिरव्ययः साम्भवो भावनो भर्ता प्रभव प्रभरीश्वरः स्वयंभू शम्भुरादित्यः पुष्कराक्षो महास्वनः अनादिनिधनो धाता विधाता धातुरुत्तमः अप्रमेयो ऋषिः केशः पद्मनाभो मरप्रभुः विश्वकर्मा मनुस्त्वष्टः स्तविष्टस्तविरो ध्रुवः अग्राह्य शाश्वतः